खलुदं ब्रह्माते त्वं साक्षादात्मात् नित्यं सततं वच्मे सत्यं वच्मे अवत्वं माम् अववक्तारम् अवधोतारम् अवधातारम् अवधातारम् अवानुतारम् नित्यं अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवदोर्ध्वात्तात् अवाभरात्तात् सर्वतोऽनन्ताय वायुरन्तात् वाङ्मयत्वं चिन्मयः समानन्दमयत्वं ब्रह्ममयः त्वं सच्चिदानन्दात्मके योगे त्वं मूलाधारस्थितो नित्यं त्वं सत्यत्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रः त्वमिन्द्रस्त्वं अग्रेष्ठम् अर्धेन्द्रवेदमुदारेण वृद्धं ये तत्तव मनस्वनो स्कन्धः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि जगद्वयं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पये स्वपूजितं भक्तानुकम्पये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्री वरवरदमूर्तये नमो नमः एतत्सर्वशीर्षयो निकृतं धातुं नाशयते सायं प्रातःप्रयज्ञानो पापो पापो भवते सर्वत्राधेयानो पवित्रो भवते धर्मार्थकाममोक्षं च विन्दते।